नमस्कार। प्रातः स्मरणीय परम पूज्य गुरु जी के चरणों में मैं नमन अर्पित करता हूँ। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूँ। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। इदं कविभ्यः पूर्वेभ्यो नमो वाकं हे वन्दे महिजतां वाणीम् अमृताम् आत्मनः कलाम्। श्रुतिशास्त्रसमग्रार्थप्रत्ययप्रेप्सुमात्मजम् अव्यादव्ययवात्सल्यवाराशिरिह शारदा। श्री गुरुभ्यो नमः। सम्प्रति व्यञ्जनावृत्तिः इति काव्यशास्त्रीयं विषयं प्राधान्येन काव्यप्रकाशग्रन्थमवलम्ब्य यथामति अत्र प्रस्तोतुम् इच्छामि। लोके शब्दः प्रयुज्यते अर्थप्रतिपादनार्थं। तर्हि शब्दः अर्थं प्रतिपादयति। प्रयुक्तः सर्वोऽपि शब्दः श्रोतुः अर्थप्रतिपादकः भवत्येव इत्यत्र श्रोतुः अपि भाषाज्ञानं शब्दज्ञानम् अपेक्षते। केवलं शब्दज्ञानमात्रेण श्रोतुः अर्थावगमः भवति वा इति चेत् न। तत्रापि श्रोतुः वृत्तिसहकृत शब्दज्ञानम् अपेक्षते एव। तदा श्रोता शब्दं श्रुत्वा अर्थम् अवगच्छति। घटम् आनयतु इति वाक्यं श्रुत्वा घटपदार्थ आनयन रूप अर्थम् अवगच्छति। तर्हि शब्दस्य अर्थबोधने वृत्तिः काचित् नियता अस्ति इति सिद्धं भवति। वृत्तिः नाम वृतुवर्तने इति धातोः तिन् प्रत्ययेन निष्पन्नः अयं शब्दः। शब्दस्य अर्थे व्यापारः इति वृत्तिशब्दार्थः। वृत्तिविचारः अनेकेषु शास्त्रेषु व्याकरणे, मीमांसायां, न्याये, पदवाक्यप्रमाणशास्त्रेषु वृत्तिविचारः कृतः वर्तते। विशेषतया काव्यशास्त्रेपि वृत्तिविचारः कृतः। काव्यशास्त्रम् इति विशिष्टं किञ्चित् तत् शास्त्रं। काव्यञ्च तत् शास्त्रञ्च काव्यशास्त्रं, काव्यस्य शास्त्रं काव्यशास्त्रम् इति उभयथा अपि काव्यशास्त्रम् उपपादयितुं शक्यते। काव्यस्य काव्यञ्च तत् शास्त्रं च इति कर्मधारयः इति अवलम्ब्यते काव्यमेव शास्त्रम् इत्यर्थः। काव्यमेव शास्त्रम् इत्युक्ते कान्तासम्मितं तत् काव्यम् उपदिशति। व्यवहारादिकं धर्माधर्म विवेकम् उपदिशति इत्यतः तत् काव्यमेव रघुवंशादिकं रामायणादिकं काव्यमेव शास्त्रं भवति इति काव्यञ्च तत्शास्त्रञ्च इत्यस्य अभिप्रेतः अर्थः। काव्यस्य शास्त्रम् इति यदि तत्पुरुषसमासम् अवलम्बेमहि तर्हि
का रघुवंशादेः रामायणादेः काव्यस्य स्वरूपनिर्णायकं शास्त्रम् इत्यर्थः। तत्र स्वरूपप्रतिपादकं तद्भवति। काव्यस्य स्वरूपं कीदृशं कथम् इति तत्प्रतिपादकं भवति काव्यस्य शास्त्रं। तत्र काव्यस्य शास्त्रम् इत्यर्थे भरतप्रभृतिभिः आलङ्कारिकैः प्रवर्तिताः ग्रन्थाः काव्यशास्त्रत्वेन परिगण्यन्ते। लक्षणग्रन्थाः इत्युच्यन्ते भरत, भामह, दण्डी, आनन्दवर्धन, काव्यप्रकाशकार मम्मटभट्टः इत्यादयः सर्वेपि अत्र लाक्षणिकाः भवन्ति। तर्हि लक्षणग्रन्थेषु काव्यस्य स्वरूपं कीदृशम् इति निर्णीतं भवति। तत्र विशेषतया वयं लक्षणग्रन्थे काव्यस्य स्वरूपं कथं निर्णीयते इति यदि परिशीलयामः, काव्यस्य लक्षणं, तस्य काव्यस्य सम्भवनीयाः दोषाः, काव्ये उत्कर्षजनकाः गुणाः अलङ्काराः, गुणाः अलङ्काराः, पुनः काव्ये परमार्थभूतः रसः इत्येते अंशाः तत्र निरूपिताः भवन्ति। एतादृशं काव्यं ध्वनिः गुणीभूतव्यङ्ग्यं चित्रं चेति त्रिविधं प्रसिद्धं। तत्र ध्वनेः गुणीभूतव्यङ्ग्यस्य च काव्यभेदस्य असङ्ख्याकाः प्रकाराः अवान्तरभेदाः सम्भवन्ति। एते असङ्ख्याकाः भेदाः सर्वेपि व्यङ्ग्यमूलकाः एव भवन्ति। स च व्यङ्ग्यः अर्थः व्यञ्जनावेद्यः। काव्यशास्त्रे अर्थः त्रिविधः स्वीकृतः: वाच्यार्थः, लक्ष्यार्थः, व्यङ्ग्यार्थश्चेति। तत्र तथा वृत्तयः अपि तिस्रः स्वीकृताः: अभिधा, लक्षण, व्यञ्जना चेति। अभिधया बोध्यः अर्थः वाच्यः, लक्षणया बोध्यः अर्थः लक्ष्यः, व्यञ्जनया बोध्यः अर्थः व्यङ्ग्यः इति एवं त्रयः अर्थाः क्रमशः पूर्वोक्तरीत्या तिसृभिः वृत्तिभिः प्रतिपादिताः भवन्ति इति लक्षणविदां राद्धान्तः। अत्र विशेषतः अस्य व्यङ्ग्यस्य महिम्ना एव काव्यप्रपञ्चः तिष्ठति इति अस्माभिः आकलनीयं। रसवादिभिः ध्वनिवादिभिः विशेषतया अत्र अवगन्तव्यः अयमंशः अस्ति। व्यङ्ग्यमहिम्नैव काव्यप्रपञ्चः तिष्ठति इति। तर्हि व्यङ्ग्यमहिमा कथं भवति, कीदृशः सः महिमा इति चेत् पश्यामः। पूर्वं ध्वनिकाव्यम् इति काव्यप्रभेदकथनावसरे उक्तं। किं तद् ध्वनिकाव्यं भवति इत्युक्ते वाच्यातिशयिनि व्यङ्ग्ये ध्वनिः तत्काव्यम् उत्तमम्। वाच्यार्थापेक्षया अधिकचमत्कारकारी व्यङ्ग्यार्थः यस्मिन् काव्ये प्रतिपादितो भवति तत् काव्यं ध्वनिकाव्यम् इत्युच्यते। तस्य व्यङ्ग्यार्थस्य तस्मिन् काव्ये प्राधान्यात् तत् काव्यम् उत्तमकाव्यम् इति कथ्यते। तर्हि द्वितीयं तावत् गुणीभूतव्यङ्ग्यं काव्यम् इति उच्यते। तत्र व्यङ्ग्यार्थः नातिशयितरूपेण वाच्यार्थापेक्षया अनधिकचमत्कारकारी व्यङ्ग्यार्थः यस्मिन् काव्ये प्रतिपादितो भवति तत् काव्यं भवति गुणीभूतव्यङ्ग्यं काव्यम् इति। अत्र इदानीम् अधिकचमत्कारकारी अनधिकचमत्कारकारी व्यङ्ग्यः अर्थः इति कथं निर्णेयः इति चेत् तत्र यः अर्थः सहृदयस्य
अधिक आनंदजनकः गुण अलंकारादिभिः शोभितः व्यङ्ग्यः अर्थः यः अधिकम् आनन्दं जनयति सः अधिकचमत्कारकारी इति निर्णयः। यः नाधिकं वाच्यार्थापेक्षया अधिकं चमत्कारं न जनयति सः अनधिकचमत्कारी व्यङ्ग्यः अर्थः इति निर्णयः। एवं व्यङ्ग्यार्थस्य अधिकचमत्कारित्व नाधिकचमत्कारित्वाभ्यां ध्वनिकाव्यं गुणीभूतव्यङ्ग्यकाव्यं च सिद्ध्यति। तर्हि उभयत्रापि काव्यविभागे काव्यप्रभेदे ध्वनिकाव्ये गुणीभूतव्यङ्ग्यकाव्ये च व्यङ्ग्यम् अपेक्षितम् इति तु सिद्धम्। एतादृशं व्यङ्ग्यं कया वृत्त्या प्रतिपाद्य इति चेत् आलङ्कारिकाणाम् अयं सिद्धान्तः इदं व्यङ्ग्यं व्यञ्जनावेद्यम् इति। तर्हि का नाम व्यञ्जना इति जिज्ञासा उदेति। तत्र लक्षणविद्धिः विशेषतया साहित्यदर्पणकारेण इदं लक्षणं विहितं विरता स्वभिधाद्यासु ययार्थो बोध्यते परः सा वृत्तिर्व्यञ्जना नाम शब्दस्यार्थाधिकस्य च इति। अभिधावृत्त्या वाच्यार्थे प्रतिपादिते लक्षणावृत्त्या लक्ष्यार्थे च प्रतिपादिते सति या वृत्तिः तृतीयम् अर्थान्तरं प्रतिपादयति सा वृत्तिः व्यञ्जना इति। सा व्यञ्जना वृत्तिः शब्दस्य शब्दैकदेशस्य प्रकृतेः प्रत्ययस्य वाक्यस्य अर्थस्य च चेष्टायाः च वृत्तिः भवति सा इति अस्याः व्यञ्जनावृत्तेः विशेषः। अभिधायाः लक्षणायाश्च शब्दे वर्तमानत्वं शब्दे एव वर्तमानत्वम् अस्याः वृत्तेः शब्दे तद् इतरस्थले च अर्थे पुनः शब्दैकदेशे वाक्ये इत्यादौ विद्यमानत्वं व्यञ्जनायाः अस्ति इति शब्दस्य अर्थाधिकस्य च इत्यनेन तद् निरूपितं। वयं शब्दे व्यञ्जना अस्ति, शब्दैकदेशे व्यञ्जना अस्ति, वाक्ये अस्ति, अर्थे अस्ति इति तु अग्रे विषयनिरूपणावसरे तत् अवलोकयामः। तर्हि इदानीम् एवं शब्दार्थादिनिष्ठ वाच्य लक्ष्य भिन्न अर्थ प्रतिपादिका रसाद्यर्थ प्रतिपादिका वृत्तिः व्यञ्जना इति एकेन वाक्येन व्यञ्जनायाः स्वरूपं वक्तुं शक्यते। इयं व्यञ्जना शाब्दी आर्थी इति द्वेधा विभक्ता। शाब्दी व्यञ्जना तत्र शब्दगता पूर्वोक्तरीत्या शब्दगता व्यञ्जना शाब्दी इति कथ्यते। शाब्द्यामपि व्यञ्जनायां पुनः द्वैविध्यं तत्र अभिधामूला व्यञ्जना लक्षणामूला व्यञ्जना चेति। शाब्दी व्यञ्जना इत्युक्ते यस्यां व्यञ्जनायां शब्दः परिवृत्तिं न सहते शब्दपरिवृत्त्यसहत्वे शाब्दी व्यञ्जना शब्दपरिवृत्तिसहत्वे आर्थी व्यञ्जना इति व्यवस्था। तर्हि शाब्दी व्यञ्जनायामपि पुनः अभिधामूला लक्षणामूला इति द्विधा विभागः शाब्दी व्यञ्जनायाः। वयं व्यञ्जनायाः स्वरूपम् इदानीं ज्ञात्वा अग्रे व्यञ्जनायाः विस्तरः काव्येषु कथमस्ति इति परिशीलयामः। तेन साकल्येन व्यञ्जनाप्रपञ्चः किञ्चित् आकलितः भवति। ततः परं मुख्यतया व्यञ्जनायाः विसंवादाः अस्माभिरवलोकनीयाः। तर्हि इदानीं व्यञ्जनायाः विस्तरः काव्यप्रपञ्चे कथमस्ति इति
जिज्ञासायां शाब्दीव्यञ्जनायाः यद् वैविध्यमस्ति अभिधामूला लक्षणामूला चेति तत्र अभिधामूला व्यञ्जनाम् अवलोकयामः। यस्याः व्यञ्जनायाः मूलं कारणम् अभिधा भवति सा अभिधामूला व्यञ्जना इति। अभिधया वाच्यार्थे प्रतिपादिते सति व्यञ्जनया व्यङ्ग्यार्थस्य प्रतिपादनं भवति। तर्हि तत्र व्यङ्ग्यार्थप्रतिपादिका सा वृत्तिः अभिधामूला व्यञ्जना इत्युच्यते। तस्याः लक्षणं विहितम् अनेकार्थस्य शब्दस्य वाचकत्वे नियन्त्रिते संयोगाद्यैरवाच्यार्थधीकृद्व्यापृतिरञ्जनम्। संयोगाद्यैः अवाच्यार्थधीकृद्व्यापृतिः अञ्जनम्। अञ्जनं नाम व्यञ्जनं। व्यञ्जनम् इत्युक्ते व्यञ्जनावृत्तिः। का व्यञ्जना सा इत्युक्ते अभिधामूला व्यञ्जना। का सा अभिधामूला व्यञ्जना? अवाच्यार्थधीकृद्व्यापृतिः। वाच्य लक्ष्य भिन्नार्थ प्रतिपादिका व्यापृतिः। प्रतिपादको व्यापारः अभिधामूला व्यञ्जना इत्युच्यते। सः कः अवाच्यार्थधीकृद्व्यापृतिः? वाच्यलक्ष्य भिन्नार्थ प्रतिपादकः व्यापारः सः कीदृशः इति चेत् संयोगादिभिः हरिणा उक्तैः अभिधा नियामकैः अनेकार्थस्थले नानार्थस्थले एकस्य अर्थस्य नियमने जाते सति अपरस्य अर्थस्य प्रतिपादनं या वृत्तिः करोति सा अभिधामूला व्यञ्जना इत्युच्यते। इत्युक्ते नानार्थस्थले एवं व्यवस्था शाब्दबोधः कथं भवति नानार्थस्थले इति। तत्र प्रथमं तावत् अनेकेषाम् अर्थानां प्रतिपादक शब्दघटकीभूत वाक्यस्य श्रवणं भवति। वाक्यश्रवणे सति तस्य नानार्थक शब्दस्य अनेके अर्थाः उपस्थिताः भवन्ति। उपस्थितानाम् अर्थानां कस्मिन् अर्थे तात्पर्यमिति तात्पर्यसन्देहः भवति। तात्पर्यसन्देहे सति एतेषां संयोग विप्रयोगादीनाम् अभिधानियामकानां परिशीलनं भवति। परिशीलने कृते सति संयोगादिषु अन्यतमेन अभिधानियामकेन विवक्षितस्य अर्थस्य नियमनं भवति। अभिधायां नियमनं भवति। तदा अभिधया प्रकृतस्यैव अर्थस्य बोधः भवति इति क्रमः। एवं सशङ्खचक्रो हरिः इति नानार्थस्थले शङ्खचक्राभ्यां सहितः हरिः इति अर्थके तस्मिन् वाक्ये नानार्थकः हरिशब्दः कोशबलात् अत्र यमानिलेन्द्रचन्द्रार्क विष्णुसिंहांशु वाजिषु शुकाहि कपिभेकेषु हरिर्ना कपिलेत्रिषु इति कोशबलात् हरिशब्दः नानार्थकः इति तेषाम् अनेकेषाम् अर्थानाम् उपस्थितौ प्रकृतस्थले सशङ्खचक्रौ हरिः इत्यत्र हरिशब्दस्य कः अर्थः अभिप्रेतः इति संशये जाते संयोगादीनां परिशीलनं क्रियते। संयोगः तत्र प्रसिद्धः सम्बन्धः। शङ्खचक्रयोः प्रसिद्धः सम्बन्धः अनेकेषु हरिरूपेषु अर्थेषु मध्ये विष्णावेव वर्तते इति कृत्वा हरिशब्दस्य विष्णुः अत्र अभिप्रेतः अर्थः इति शङ्खचक्राभ्यां सहितः हरिः नाम विष्णुः इति अर्थनिर्णयः क्रियते। एवं संयोगादिभिः अभिधानियामकैः एकस्य अर्थस्य नियमनं क्रियते। एकस्य अर्थस्य नियमनानन्तरं यदि प्रतिभादि सहृदयतावशात् भावयित्री प्रतिभावशात् सहृदयस्य अर्थान्तराभिव्यक्तिः यदि भवति अर्थान्तरस्य प्रतीतिः यदि भवति तर्हि तस्य अर्थान्तरस्य प्रतीतिः कया वृत्त्या इति चेत् अस्माभिः उच्यते तत्र अभिधामूला व्यञ्जनया इति उक्तम्। द्वितीया भवति लक्षणामूला व्यञ्जना इति।
यस्य प्रतीतिमाधातुं लक्षणा समुपास्यते फले शब्दैकगम्यत्वे व्यञ्जनान्नापरा क्रिया इति। व्यङ्ग्यार्थस्य प्रतीतिं कर्तुमेव यत्र लक्षणायाः स्वीकारः भवति तत्र फलरूपस्य तस्य अर्थस्य प्रयोजनरूपस्य तस्य अर्थस्य प्रतिपादनकर्त्री प्रतिपादिका वृत्तिः लक्षणामूला व्यञ्जना इति। लक्षणामूलं यस्याः सा लक्षणामूला तत्र लक्षणामूला व्यञ्जना इत्युच्यते। यथा सौभाग्यस्तुषारावृतमण्डलः निश्वासान्धैवादर्शश्चन्द्रमा न प्रकाशते इति किञ्चित् उदाहरणम्। तुषारावृतमण्डलः रविसङ्क्रान्तसौभाग्यः तुषारावृतमण्डलः चन्द्रमाः न प्रकाशते। कीदृशः सः इति चेत् निश्वासान्धः आदर्शः इव विद्यमानः। आदर्शः दर्पणः। कीदृशः दर्पणः? निश्वासेन अन्धः दर्पणः इव सः न प्रकाशते, चन्द्रमाः न प्रकाशते। किमर्थं? सः तुषारावृतमण्डलः अस्ति। चन्द्रस्य स्वयं प्रकाशः इदानीं नाभिव्यज्यते इति कारणात् सः शोभारहितः वर्तते इति शोभारहितस्य चन्द्रस्य वर्णनपरके अस्मिन् श्लोके निश्वासान्धैव आदर्शः इति किञ्चित् किञ्चित् चरणमस्ति। अत्र निश्वासेन अन्धः आदर्शः इव इति। दर्पणः निश्वासेन अन्धः इति उक्तम्। अत्र अन्धशब्दस्य दृष्टिहीनत्वम् इत्यर्थः। दृष्टिहीनः अन्धः। तर्हि दृष्टिहीनत्वम् अस्मिन् आदर्शे दर्पणे न सम्भवति अचेतनकारणात्। दर्पणस्य चेतनधर्मः दृष्टिहीनत्वं, दर्पणस्तु अचेतनः। तर्हि अत्र मुख्यार्थः बाधितः इति कृत्वा अन्धशब्दस्य लक्षणया अर्थान्तरं स्वीकरणीयं। विच्छायत्वम् इति छायाराहित्यम् इति अर्थः स्वीक्रियते। ततः छायारहितः दर्पणः इव कान्तिरहितः अन्धशब्दस्य मलिनरूपः अर्थः अत्र स्वीक्रियते, मलिनः इति। तर्हि मलिनः दर्पणः इव चन्द्रमा न शोभते न प्रकाशते इति। तस्य तात्पर्यं कुत्र इति चेत् फलप्रकाशने। अस्याः लक्षणायाः तात्पर्यं मुख्यम् उद्देश्यं कुत्र इत्युक्ते फलं प्रतिपादयितुं। फलं नाम प्रयोजनं। किं तत् प्रयोजनम् इति चेत् तत्र विच्छायत्वं कान्तिहीनतातिशयः प्रयोजनं। कान्तिहीनतातिशयः कुत्र इति चेत् मुख्ये प्रतिपाद्ये चन्द्रमसि। चन्द्रः अत्यन्तं कान्तिहीनः इति प्रतिपादयितुम् इच्छन् कविः निश्वासान्धस्य आदर्शस्य उपमानतां प्रदर्शयति। अतः अत्र फलप्रतिपादनार्थं प्रयोजनप्रतिपादनार्थं लक्षणा यत्र उपास्यते स्वीक्रियते तत्र लक्षणामूला व्यञ्जना इति उक्तमस्ति। लक्षणामूलायाः व्यञ्जनायाः इतोपि स्पष्टप्रतिपत्त्यर्थं प्रसिद्धम् उदाहरणमस्ति गङ्गायां घोषः इति। घोषः आभीरपल्ली। गङ्गा शब्दस्य प्रवाहः अर्थः। आभीरपल्ली तु प्रवाहे स्थातुं न शक्नोति इति आभीरपल्ल्याः घोषस्य अधिकरणत्वं गङ्गायां प्रवाहे न सम्भवति इत्यतः मुख्यार्थस्य बाधा अत्र दृश्यते। तदा मुख्यार्थबाधा सत्वे लक्षणया गङ्गाशब्दस्य तटरूपार्थः स्वीकरणीयः। तटस्य तु अधिकरणत्वं तटे घोषस्य अधिकरणत्वम् अस्ति इति कृत्वा गङ्गातटे घोषः इति लक्ष्यार्थेन वाक्यार्थः लक्ष्यार्थे स्वीक्रियमाणे वाक्यार्थः तत्र उपपन्नः भवति। किमर्थं गङ्गातटे घोषः इति वक्तव्ये गङ्गायां घोषः इति वक्त्र प्रयुक्तम् इति जिज्ञासायां फलैकगम्यत्वे अत्रापि
फलप्रतिपादनं तेन उद्दिष्टं वक्त्र किं तत् फलम् इति चेत् शैत्यं पावनत्वम् इति उच्यते। शीतत्व पावनत्वरूपः अर्थः तटे अभिप्रेतः अस्ति। तादृश शीतत्व पावनत्व विशिष्ट तटे मम घोषः अस्ति इति वक्तुः प्रतिपाद्यमस्ति। तत्प्रतिपादनार्थं तत्र सः गंगायां घोषः इति वाक्यं प्रयुङ्क्ते। गंगा तटे घोषः इति उक्ते सति शीतत्वं पावनत्वं च किं नावगम्यते इति चेत् शीतत्वपावनत्वं गंगा तटापेक्षया गंगायामेव प्राचुर्येण आधिक्येन अतिशयितरूपेण वर्तते इत्यतः गंगा तटे घोषः इति प्रयोगापेक्षया गंगायां घोषः इति प्रयोगेन सः तादृश प्रयोजनातिशयं प्रतिपादयितुम् इच्छन् गंगायां घोषः इति वाक्यं प्रयुङ्क्ते इति तत्र ज्ञातव्यम्। एवञ्च लक्षणास्वीकारेण गंगातीरं किमस्ति गंगातीरे घोषः इति आयाति। पुनः व्यञ्जनास्वीकारेण लक्षणामूला व्यञ्जनास्वीकारेण गंगातीरं शीतत्वपावनत्व धर्मविशिष्टम् इति बोधः आयाति। ततः मानसिकः बोधः शीतत्वपावनत्व धर्म घोषः इति एवं लक्षणामूला व्यञ्जना स्थलम्। एवं शाब्दी व्यञ्जनायाः द्वौ प्रकारौ सम्भवतः। पुनः आर्थी व्यञ्जना इति अत्र तु नानाविध निमित्तवशात् यत्र व्यञ्जनया अर्थान्तर प्रतीतिर्भवति तत्र आर्थी व्यञ्जना इत्युच्यते। निमित्तानि कानि तानि वक्तृबोद्धव्यकाकूनां वाक्यवाच्यान्यसन्निधेः प्रस्तावदेशकालादेः वैशिष्ट्यात् प्रतिभाजुषां योऽर्थस्यान्यार्थधीहेतुर्व्यापारो व्यक्तिरेव सः। वक्तृवैशिष्ट्यात् बोद्धव्यवैशिष्ट्यात् काकुवैशिष्ट्यात् वाक्यवैशिष्ट्यात् वाच्यवैशिष्ट्यात् अन्यसन्निधिवैशिष्ट्यात् प्रस्ताववैशिष्ट्यात् कालवैशिष्ट्यात् देशवैशिष्ट्याच्च यः अन्यः अर्थः प्रतिपाद्यते सः तस्य अर्थस्य प्रतिपादिका वृत्तिः इयम् आर्थी व्यञ्जना इत्युच्यते। वक्तृवैशिष्ट्यं नाम यः वक्ता वाक्यस्य प्रयोक्ता तस्य महिम्ना अर्थान्तर प्रतीतिः इति वक्तृवैशिष्ट्यं तत्र अवलम्बनीयं भवति। तो एकं किञ्चित् उदाहरणं वाच्यवैशिष्ट्यस्य पश्यामः। वाच्यस्य अर्थस्य वैशिष्ट्यबलादेव व्यङ्ग्यार्थस्य प्रतीतिः। तत्र एकः कृती शकुन्तेषु योन्यं शक्रा न याचते इति किञ्चित् उदाहरणं। शकुन्तेषु एकः कृती, शकुन्तः पक्षिः, तर्हि पक्षिषु एकः कृती धन्यः, एकः पक्षी धन्यः। कः सः? यः शक्रादन्यं न याचते, इन्द्रात् अपरं न याचते। कः सः पक्षी इति चेत् सः चातकपक्षी इति उच्यते। तर्हि इन्द्रादन्यं चातकपक्षी न याचते, सः चातकपक्षी धन्यः इति। सामान्यम् अन्यं कञ्चन सः न याचते, अतः याचते चेत् शक्रमेव याचते इति वाच्यः अर्थः। अस्मात् वाच्यार्थात् वाच्यस्य वैशिष्ट्यात् अर्थान्तरस्य प्रतीतिरत्र भवति। याचकस्य भिक्षुकस्य धन्यस्य भिक्षुकस्य वृत्तान्तः अपि अत्र प्रतीयते। यः आढ्यात् अन्यं न याचते सः एव भिक्षुकः धन्यः कृतकृत्यः इति। सः याचते चेत् श्रीमन्तमेव याचते, तत्र अधिक श्रीलाभहेतोः। अन्यं सामान्यं जनं न याचते इति एतादृशः व्यङ्ग्यः तत्र वाच्यस्य वैशिष्ट्यात् प्रतिपाद्यते इत्यतः आर्थी व्यञ्जनायाः वाच्यवैशिष्ट्यात् जायमानायाः किञ्चिदत्र उदाहरणम्। एवं इतर वैशिष्ट्यानि अपि अवलोकनीयानि भवन्ति। इत्थं रूपेण व्यञ्जनायाः विस्तरः काव्यप्रपञ्चे
सर्वत्र अवलोकनीयो भवति। तर्हि व्यञ्जनायाः स्वरूपम् अवगतं, तद् भेदप्रतिपादनेन विस्तरः अवगतः। एतत् अंश अवलम्बनेन काव्येषु एतस्याः व्यञ्जनायाः प्रसारः सर्वत्र वर्तते, तन्महिम्ना एव काव्यं महीयते इति अस्माभिः ज्ञातव्यमस्ति। अतः काव्यार्थस्य निर्णये व्यञ्जना अनिवार्या अपरिहार्या भवति। काव्यार्थस्य निर्णये काव्यस्य अर्थः प्रधानतया काव्ये प्रतिपाद्यः अर्थः भवति यः हृद्यः सहृदयवेद्यः अधिकचमत्कारकारी इति उच्यते, सः खलु काव्यस्य परमार्थः इति। सः वस्तु अलङ्कार रसरूपेण त्रिधा विद्यमानः व्यङ्ग्यः एव अर्थः काव्ये कविभिः प्रतिपादयितुम् इष्टः भवति। अतः एव कवीनां काव्ये प्रवृत्तिः, काव्यरचनायां सहृदयानाम् अध्ययने पठने प्रवृत्तिरपि तादृश अर्थज्ञानपूर्वक आस्वादनार्थमेव प्रवृत्तिः इत्यतः काव्ये परमार्थः व्यङ्ग्यः इत्येव आयाति। एतादृशस्य व्यङ्ग्यस्य अर्थस्य प्रतिपादनं व्यञ्जनां विना उपपादयितुं न शक्यते इति इतः परम् अवलोकनीयम् अस्ति अस्माभिः। अतः तत्र काव्यप्रपञ्चे काव्यविद्धिः काव्यार्थनिर्णयार्थं व्यञ्जना अनिवार्या अपरिहार्यतया स्वीकरणीया इति विषयः। इदानीं व्यञ्जनायाः नानाविधा व्यञ्जना अस्ति इति उक्तं। तत्र तादृशः अर्थः चमत्कारातिशयेन प्राधान्यं भजते काव्ये इति उक्तं। काव्ये चमत्कारातिशयः यः अर्थः वर्तते सः तत्का अर्थबलादेव काव्यं ध्वनिकाव्यम् इति उच्यते। तादृशध्वनिकाव्यं ध्वनिः अपि अनेकविधः इति अवगन्तव्यं। काव्यस्य परमार्थः व्यङ्ग्यः, व्यङ्ग्यार्थस्य प्रतिपादिका व्यञ्जना, सा अनेकविधा भवति। व्यञ्जनायाः अनेकविधत्वात् तत्तद्व्यञ्जना वेद्यस्य अर्थस्य व्यङ्ग्यस्यापि अनेकविधत्वं, तस्य व्यङ्ग्यस्य चमत्कारजनकतया प्राधान्यात् ध्वनेः अनेकत्वम् आयाति, ध्वनिः अनेकप्रकारकः भवति इति कथनस्य आशयः। तत्र ध्वनेः अनेकप्रकारेषु व्यञ्जनायाः प्रसारः अनिवार्यः इति अवलोकनपुरस्सरं तत्र व्यञ्जनां विना ध्वन्यर्थस्य उपपादनं कर्तुं न शक्यते। वृत्त्यन्तरेण प्रमाणान्तरेण वा काव्ये प्रतिपाद्यस्य मुख्यतया प्रतिपाद्यस्य अर्थस्य ध्वनिषु प्रभेदेषु ध्वनेः प्रभेदेषु प्रतिपाद्यस्य अर्थस्य व्यञ्जनाम् अन्तरा उपपादनं कर्तुं न शक्यते इति क्रमशः अवलोकयामः। मुख्यतया लक्षणामूलध्वनिः इति प्रथमं। तत्र अस्माभिः लक्षणामूला व्यञ्जना इति प्रभेदः दृष्टः। तत्र विद्यमानध्वनिं स्वीकुर्मः चेत् सः लक्षणामूलध्वनिः इत्युच्यते। लक्षणामूलव्यञ्जनया प्रतिपाद्यः अधिकचमत्कारकारी अर्थः यस्मिन् काव्ये वर्तते तत् काव्यं लक्षणामूलध्वनिकाव्यम् इत्यभिप्रेतम्। लक्षणामूलध्वनिः अर्थान्तरसंक्रमितवाच्यध्वनिः अत्यन्ततिरस्कृतवाच्यध्वनिः इति द्वैविध्यम् आप्नोति। तत्र एकं दृष्टान्तम् अवलोकयामः। अत्यन्ततिरस्कृतवाच्यध्वनेः साकल्येन भेदानां सर्वत्र भेदानाम् उदाहरणपुरस्सरं प्रदर्शनम् अस्मिन् अल्पीयसि काले असम्भवत्वात् तत्र
किञ्चित् एव अवलोकयितुं शक्नुमः। अत्यन्ततिरस्कृतवाच्यध्वनेः वाच्यार्थः यस्मिन् ध्वनौ अत्यन्तं तिरस्कृतः भवति, अत्यन्तम् अविवक्षितः भवति, सः ध्वनिः अत्यन्ततिरस्कृतवाच्यध्वनिः। अत्यन्तञ्च तत्तिरस्कृतञ्च अत्यन्ततिरस्कृतम्, अत्यन्ततिरस्कृतं वाच्यं यस्मिन् सः अत्यन्ततिरस्कृतवाच्यध्वनिः इति विग्रहः। तर्हि अस्य दृष्टान्तः अस्ति उपकृतं बहु तत्र किमुच्यते सुजनता प्रथिता भवता परं विददधीदृशमेव सदा सखे सुखितमा स्वततः शरदां शतम् इति उदाहरणम्। अत्र अपकारिणं पुरुषं प्रति, अत्यन्त अपकारिणं पुरुषं प्रति कस्यचित् विनीतस्य पुरुषस्य सज्जनस्य कथनम् इदम्। हे पुरुष, भवता अत्यन्तं बहु उपकृतं, तत्र सुजनता बहुधा सुजनता प्रथिता, एतादृशमेव विदधत्, सदा विदधत्, सुखितम् आस्व, शरदां शतं सुखितम् आस्व इति। हे सखे, उपकारः भवता महान् कृतः, सुजनता अपि भवता सर्वत्र बहुधा प्रदर्शिता, एतादृशमेव आचरणं विदधत् भवान् शतसंवत्सरान् जीवतु इति पद्यस्य आशयः। अपकारिणं पुरुषं प्रति सखे इति संबोध्य इत्थं कथयति इत्यतः अत्र मुख्यार्थः न घटते। अपकारिणि पुरुषे सखे इति संबोधनं, पुनः उपकारः महान् कृतः, बहु उपकृतम् इति अर्थः न घटते इत्यतः मुख्यार्थः अत्र बाधितः इति वक्तव्यम्। बाधिते मुख्यार्थे सति तदुपपादनाय लक्षण अवलम्बनीय, तत्र उपकृतम् इत्यस्य विरोधलक्षणया अपकृतम् इति अर्थः स्वीक्रियते। तर्हि भवता बहु अपकृतं, भवान् अत्यन्तम् अपकारं कृतवान् इति अर्थः तेन लक्षणया अवगम्यते। अत्यन्त अपकारः कृतः इति वक्तव्ये उपकृतं बहु उपकृतम् इति किमर्थं कथितम् इति जिज्ञासायाम् अत्रापि फलं स्मर्तव्यं, प्रयोजनं। सः भवता कृतः अपकारः शब्दशः वक्तुमपि न शक्यते, मुखे उद्घाटयितुमपि न शक्यते इति उद्देशेन अपकारातिशयं ख्यापयितुम् उपकृतं बहु उपकृतं भवता इति कथयति। तेन अपकारातिशयः अत्र मुख्यं फलं भवति वक्तुः। तर्हि मुख्यं फलम् अपकारातिशयरूपं केन व्यापारेण गम्यम् इति चेत् अत्र लक्षणामूलव्यञ्जनया इत्युच्यते। अतः अपकारातिशयरूपव्यङ्ग्यः अर्थः अत्र लक्षणामूलव्यञ्जनया वेद्यः। अपकारातिशयः भवता कृतः इति अर्थः यदा अवगम्यते सहृदयस्य हृद्यत्वं सम्पादितं भवति। सहृदयः रमणीयः अयमर्थः, अपकारातिशयः भवता कृतः इति वक्तुम् इत्थं उपकृतं बहु इति कथितवान् इति एतदेव हृद्यम् अथवा हृद्यः अयमर्थः इत्यतः अपकारातिशयरूपमर्थमादाय अत्र लक्षणामूलध्वनिरस्ति इति उच्यते। एतादृशलक्षणामूलध्वनि अर्थः यः अस्ति अपकारातिशयः, सः अभिधया बोध्यताम् इति शङ्कायाम् अभिधायाः प्रसक्तिरेव न भवति। सङ्केतितार्थबोधनादेव अभिधा इति कथ्यते। सङ्केतितस्य अर्थस्यैव बोधन सामर्थ्यम् अभिधायाः अस्ति। अत्र अपकारातिशयः इत्यर्थः बहु उपकृतम् इति शब्दस्य सङ्केतितो नास्ति। अतः असङ्केतितस्य अर्थस्य बोधने अभिधा न क्षमा न समर्था इत्यतः अभिधा नाभिधा समयाभावात्, समयः सङ्केतः, सङ्केतो नास्ति इत्यतः अभिधायाः प्रवृत्तिः अत्र न शङ्कनीया।
लक्षणप्रवृत्तिः वा भवतु इति लक्षणावृत्त्या एव अपकारातिशयरूपः अर्थः प्रतिपाद्यतां तेन वृत्त्यन्तरस्वीकार गौरवं न भवति इति शङ्कायामपि लक्षणायाः प्रसक्तिः कुत्र मुख्यार्थबाधादिनिमित्तसत्त्वे एव लक्षणायाः प्रसक्तिः अंगीकृता अस्ति। प्रकृतस्थले तु अपकारातिशयरूपस्य अर्थस्य प्रसंगे प्रतिपादनवेलायां मुख्यार्थबाधो नास्ति। मुख्यार्थः कः इति चेत् उपकृतम् इति मुख्यार्थः, उपकारः कृतः इति। तथा सति लक्षणया लक्ष्यार्थः अवलम्बितः मुख्यार्थबाधः अस्ति इति कृत्वा तत्पश्चात् तृतीयकक्षायां खलु व्यङ्ग्यार्थबोधः अपकारातिशयः इति। व्यङ्ग्यार्थबोधावसरे मुख्यार्थस्य बाधा तु नास्ति। मुख्यार्थबाधा या प्रथमकक्षायां मुख्यार्थबाधा तस्याः परिहारः द्वितीयकक्षायां लक्षणावलम्बनेन तत्पश्चात् व्यङ्ग्यार्थस्य प्रतीतिः। व्यङ्ग्यार्थप्रतीतिवेलायां तु मुख्यार्थबाधाः अस्ति वा इति प्रश्ने सति नास्ति इत्येव उत्तरम्। अतः मुख्यार्थबाधरूपनिमित्तस्य असत्वात् लक्षणापि हेत्वभावात् नास्ति इति अत्र वक्तव्यं भवति। गङ्गायां घोषः इति प्रसिद्धे उदाहरणेपि तथैव अत्र अस्माभिः अवगन्तव्यं भवति। शीतत्वपावनत्वरूपः अर्थः लक्षणया प्रतिपाद्यताम् इति जिज्ञासाय तत्र मुख्यार्थबाधादि हेतुः शीतत्वपावनत्वरूप प्रयोजनार्थप्रतिपादनवेलायां नास्ति इत्यतः तत्र लक्षणाप्रसारः न सम्भवति इति विचारः विस्तृतरूपेण काव्यप्रकाशस्य द्वितीये उल्लासे कृतः वर्तते। तत्रापि पुनः विशिष्टे लक्षणा भवतु इति शीतत्वपावनत्व विशिष्टतटप्रतीतिः लक्षणया भवतु इति आशङ्क्य समाहितम्। केवल तटप्रतीतिः लक्षणया भवति, शीतत्वपावनत्वप्रतीतिः व्यञ्जनया इति आलङ्कारिकैः भवद्भिरुच्यते खलु। तत्र शीतत्वपावनत्वविशिष्टतटस्य प्रतीतिः लक्षणया भवतु इति शङ्कायां विशिष्टे नैव लक्षणा इति ज्ञानस्य विषयोऽन्यः फलमन्यदुदाहृतम्। तत्र घटमहं जानामि इत्यत्र अनुव्यवसायरूप अर्थः अर्थो वा अथवा ज्ञाततारूपः अर्थो वा अन्यः भवति। घटज्ञानम् अन्यद् भवति इति ज्ञानम् अन्यत् फलम् अन्यत्। अत्र लक्ष्यार्थः ज्ञाततारूपेण विद्यमानः लक्ष्यार्थः अन्यः, तस्य लक्ष्यार्थस्य फलरूपेण विद्यमान शीतत्वपावनात्मिकम् अन्यत् इति तयोर्भेदसत्वात् भिन्नयोर्द्वयोः एकवृत्तिप्रतिपादकत्वं वक्तुं न शक्यते इति उक्त्वा किञ्च लक्षणा निमित्तत्वेन स्वीक्रियते। लक्षणायाः सत्वादेव तत्र शीतत्वपावनत्वरूप अर्थस्य प्रतीतिः। तर्हि निमित्तं प्रथमं, पश्चादेव तत् फलम्। अतः नाम कारणं पूर्वं, फलं कार्यं पश्चादिति तयोः प्रतिपादनमपि कालकृत पौर्वापर्य सत्वात् प्रतिपादनस्यापि एकवृत्तिवेद्यत्वं तत्र वक्तुं न शक्यते इति प्रयोजनरूपस्य अर्थस्य प्रतिपादनार्थं वृत्त्यन्तरमेव शरणीकरणीयम् इति तत्र ज्ञायते। विशिष्टे लक्षणापि तत्र वक्तुं न शक्यते इति विषयः। एवं लक्षणामूलध्वनिः ज्ञायते। ततः अभिधामूलध्वनिः असंलक्ष्यक्रमः संलक्ष्यक्रमः इति द्विधा दृश्यते। तत्र असंलक्ष्यक्रमः इत्युक्ते रसः, काव्यस्य परमार्थः रसः इति उच्यते। रसः इति व्यञ्जनप्रतिपादनवेलायां रसः इति एकः पदार्थः उच्यते चेत्
तस्य पदार्थस्य प्रतिपादनार्थम् अभिधा वा लक्षणा वा न संभवत्येव प्रतिपादनं कर्तुम् इति ज्ञायते सहृदयैः। किन्तु रसः इति पदार्थोऽपि काव्यशास्त्रीयः आलङ्कारिकसिद्धः इति कृत्वा तस्य पदार्थस्य परिचयः शास्त्रान्तरे न वर्तते इत्यतः अस्माभिः शास्त्रान्तरे विद्यमानस्य शास्त्रान्तरे प्रसिद्धस्य अर्थस्य वाच्यस्य लक्ष्यस्य प्रतिपादनपूर्वकं तादृशः एव अर्थः क्वचित् व्यङ्ग्यरूपेणापि प्रतीयते प्रयोजनरूपेण इति प्रदर्श्य, नाम ज्ञातात् अज्ञातं प्रति अन्यैः ज्ञाताः ये विषयाः शीतत्वपावनत्वादिरूपाः अर्थाः वाच्यवृत्त्यापि ज्ञायन्ते, तादृशाः अर्थाः गङ्गायां घोषः इति वाक्यात् व्यञ्जनावृत्त्या ज्ञायते इति प्रतिपादनेन शास्त्रान्तरे अज्ञातरूपेण विद्यमानः व्यङ्ग्यः अर्थः अथवा शास्त्रान्तरे विद्यमानैः अज्ञातपूर्वः व्यङ्ग्यः अर्थः ज्ञातुं शक्यः इति कारणात् प्रथमम् अस्माभिः वस्तुरूपेण विद्यमानः व्यङ्ग्यः अर्थः अभिधया लक्षणया वा न वेद्यते इति प्रतिपाद्यते। रसः इति तत्त्वं तु परमार्थस्तु आलङ्कारिकाणां काव्येषु प्रसिद्धः इति कृत्वा अनन्तरमेव सः प्रतिपादनीयः। अतः अभिधामूलध्वनिः इति अनन्तरं प्रसक्तः अयं विषयः। अत्र असंलक्ष्यक्रमव्यङ्ग्यध्वनिः इति सः रसादिध्वनिः उच्यते। तत्र शृङ्गारादयः रसाः भवन्ति, पुनः रसरसाभासादयः अपि भवन्ति। तादृशरसप्रतीतिः क्रमं विना वाच्यार्थव्यङ्ग्यार्थयोः अवगमनप्रतीतिक्षणे विद्यमान पौर्वापर्यक्रमलक्ष्यतां विना भवति तादृशस्य रसस्य प्रतीतिः इति कृत्वा न संलक्ष्यते वाच्यव्यङ्ग्ययोः प्रतीतिक्रमः इत्यर्थे असंलक्ष्यक्रमः इति सः प्रसिद्धः रसादिध्वनिः। यस्मिन् क्षणे वाच्यार्थे ज्ञायमाने व्यङ्ग्यार्थः शृङ्गारादि रसरूपः अपि तस्मिन् इव क्षणे ज्ञायते इत्यर्थः असंलक्ष्यक्रमः इत्यस्य। तादृश रसादिध्वनिः यथा शून्यं वासगृहम् इति प्रसिद्धे उदाहरणे शृङ्गाररसः नायिकायाः नायकं प्रति शृङ्गारः अभिव्यज्यते इति रति स्थायिभावात्मकः शृङ्गाररसः अभिव्यज्यते इति उच्यते। तादृशरसः व्यञ्जनावेद्यः, व्यञ्जन एव वेद्यः। तत्र अभिधया वा लक्षणया वा ज्ञातुं सः अर्थः न शक्यते। पूर्वोक्तरीत्यैव तत्र संकेतितत्वं वा अथवा मुख्यार्थबाधादिकं वा नास्ति इति। अत एव इतोपि अत्र एकः अंशः अवगन्तव्यः, रसः स्वप्नेपि अवाच्यः इति। रसस्य प्रतीतिः कदापि अभिधावृत्त्या न भवति इत्यर्थः, लक्षणया वा न भवति इत्यर्थः। किञ्च रसः शब्दतः उच्यते चेत् काव्ये सः दोषः, रसदोषः इति उच्यते। स्वशब्दवाच्यत्वं रसस्य व्यभिचारिभावस्य स्थायिभावस्य च शब्दतः उच्यते चेत् शृङ्गारी नायकः इति शृङ्गारोऽसौ विजृम्भते इति शृङ्गारी अथवा शृङ्गारः अथवा रसः इति शब्दः प्रयुक्तः काव्ये दोषतां प्राप्नोति। यतोहि रसः अनुभवैकवेद्यः, अनुभवैकवेद्यस्य तस्य पदार्थस्य शब्दतः कथनात् वाच्यायमानता आपादिता इति कृत्वा तस्य अनुभवैकवेद्यस्य स्वारस्यम् उद्घाटितं भवति इत्यतः तत्र दोषः आलङ्कारिकैः उक्तः। तस्मात् स्वशब्दवाच्यत्व दोषः रसस्य
शब्दतः कथने इत्यनेनापि ज्ञायते रसः अभिधावेद्यो नास्ति इति। एवं असंलक्ष्यक्रम व्यङ्ग्यस्थलं दृष्टं तस्य प्रतिपादनार्थं व्यञ्जना अवलम्बनीया इत्यपि ज्ञातम्। संलक्ष्यक्रमव्यङ्ग्यः इति अभिधामूलध्वनेः अपरः प्रभेदः। यस्मिन् ध्वनौ क्रमः संलक्ष्यते, वाच्यव्यङ्ग्ययोः पौर्वापर्यक्रमः संलक्ष्यते, सः संलक्ष्यक्रमः इति प्रसिद्धः। तत्रापि शब्दशक्तिमूलध्वनिः, अर्थशक्तिमूलध्वनिः, उभयशक्तिमूलध्वनिः इति त्रिधा विभागः, पुनः अवान्तरप्रभेदाः अपि तत्र सन्ति। केवलं तत्र शब्दशक्तिमूलध्वनेः एकं स्थलं परिशीलयामः। नानार्थस्थले शब्दशक्तिमूलध्वनिः सम्भवति। केचन शब्दाः नानार्थकाः भवन्ति, यथा एकार्थकाः बहवः शब्दाः तथा केचन नानार्थकाः शब्दाः भवन्ति, यथा पूर्वोक्तं हरिः इति शब्दः। एवं नानार्थकशब्दप्रयोगपुरस्सरम् अप्राकरणिकस्य अन्यस्य अर्थस्य प्रतिपादनं कविना क्रियते। तस्य अप्राकरणिकस्य अर्थस्य ततोपि ऊर्ध्वम् अन्यः कश्चन अर्थः तत्र प्रतिपादयितुम् इष्टः चेत् सोऽपि अर्थः। एवं प्राकरणिकार्थात् परं प्रतीतिविषयः यस्य अर्थस्य भवति तस्य अर्थस्य प्रतिपादिका वृत्तिः अत्र व्यञ्जना भवति। तादृश अर्थः अधिकचमत्कारकारी चेत् संलक्ष्यक्रमव्यङ्ग्यध्वनिः इति नाम्ना व्यपदिश्यते। एकं दृष्टान्तम् अवलोकयामः। तत्र संलक्ष्यक्रमव्यङ्ग्यध्वनेः शब्दशक्त्युद्भवध्वनेः प्रभेदस्य दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयंस्तेजसा इति। तत्र प्रोद्यद्राजकुलो गृहीतगरिमा विश्वकृतो भोगिभिः नक्षत्रेश कृतेक्षणो गिरिगुरौ गाढां रुचिं धारयन् गामाक्रम्य विभूतिभूषिततनुः राजत्युमा वल्लभः इति एकं पद्यमस्ति। भानुदेव नृपतिः तत्र उमावल्लभः इति शब्देन निर्दिष्टः। भानुदेवाख्यः कश्चन राजा अस्मिन् पद्ये वर्ण्यः। तस्य पत्नी उमा इति कृत्वा एषः उमावल्लभः। उमावल्लभः राजति। कथं राजति सः? दुर्गालङ्घितविग्रहः मनसिजं सम्मीलयन्, तेजसा मनसिजं सम्मीलयन् इत्यादि विशेषणानि तत्र सन्ति। गामाक्रम्य विभूतिभूषिततनुः उमावल्लभः राजति। एषः भानुदेवनृपतिः गां पृथिवीम् आक्रम्य व्याप्य शोभते इति तस्य वाक्यस्य अर्थः। समग्रपृथिव्याः अधिपतिः भूपतिः उमापतिः एषः राजा भानुदेवनृपतिः इति तस्य अर्थः। सर्वाणि अपि विशेषणानि अत्र द्व्यर्थकानि प्रयुक्तानि, श्लिष्टानि। द्व्यर्थकशब्दप्रयोगात् भानुदेवनृपतिपरः अर्थः यथा एकः अत्र वेद्यः तथा अन्योपि अर्थः वेद्यते। कः सः इति चेत् शिवपरकः अर्थः। उमावल्लभः इत्युक्ते उमायाः पार्वत्याः वल्लभः पतिः शिवः इति। सोऽपि शिवः दुर्गालङ्घितविग्रहः। पुनः गामाक्रम्य विभूतिभूषिततनुः, गामाक्रम्य वृषभवाहनः सः। पुनः विभूतिभूषिततनुः, भस्मधारी सः। अतः शिवः अपि अत्र प्रतिपाद्यते। किन्तु एतादृश नानार्थक पदप्रयोगघटित वाक्यस्थले अर्थनिर्णयः कथम् इति जिज्ञासायां पूर्वोक्तरीत्या संयोगादीनां साहाय्यात् प्रकरणवशात् अत्र कश्चित् कविः राजानं स्तौति इति किञ्चित् प्रकरणस्य सत्वात् प्राकरणिकार्थः उमावल्लभ भानुदेवनृपतिपरकः अर्थः प्राकरणिकः इति स्वीक्रियते। प्राकरणिकस्य अर्थस्य प्रतिपादनं तु अभिधया भवति। अभिधया प्राकरणिके अर्थे प्रतिपन्ने शिवसंबंधी अर्थोपि प्रतिपाद्यते। कुतः इति चेत् अप्राकरणिक शिवसंबंधी रूपोपि अर्थः प्रतिपाद्यते। कुतः?
नानार्थकस्य सत्वात् विशेषणानां शिवपरतयापि अन्वयस्य सत्वात्। तर्हि शिवसम्बन्धी अर्थः कथं प्रतिपाद्यते कया वृत्त्या इति चेत् तत्र प्राचीनाः आलङ्कारिकाः मम्मटादयः वदन्ति सः द्वितीयः शिवपरकः अर्थः प्राकरणिकात् भिन्नः नाम अप्राकरणिकः। अप्राकरणिकः सः अर्थः वेद्यते व्यञ्जनया इति, व्यञ्जनायाः स्थानं। तत्र व्यञ्जनया वेद्यः सः कः इति चेत् शब्दशक्तिमूलध्वनिः इति कथितं। पुनः अरे किमर्थम् अत्र एवं इष्टपदप्रयोगः उभयोः अपि अर्थयोः प्रतिपादनार्थं कविः किमर्थं स्वप्रतिभाव्ययं कुरुते इति जिज्ञासायाम् अप्राकरणिकस्य अर्थस्य वैयर्थ्यं मा प्रसाङ्क्षीत् वैयर्थ्यं मा भूत् इति धिया पुनः तृतीयकक्षायाम् अर्थान्तरम् अपि कल्पितं भवति। प्रतिभावशात् कविना तत् प्रकाशयितुम् इष्टञ्च। किं तत् इति चेत् उमावल्लभः उमावल्लभ इव। उमावल्लभः भानुदेवनृपतिः उमावल्लभः इव शिवः इव। प्रथमं तावत् अभिधया भानुदेवनृपतिः प्रतिपादितः, अनन्तरं व्यञ्जनया शिवः प्रतिपादितः। एवं पुनः द्वयोः उपमानोपमेयभावः भानुदेवनृपतिः शिवः इव इति उपमानोपमेयभावरूपः अर्थः नाम उपमालङ्कारः। कथं वेद्यः अयम् इति चेत् अयमपि व्यञ्जनावेद्यः, शब्दः नास्ति तत्र। तृतीयकक्षायां सहृदयतावशात् ज्ञायमानः अयमर्थः इति उपमालङ्कारः व्यञ्जनया वेद्यः सः ध्वनिः इति कथ्यते। सः अत्र शब्दशक्तिमूलध्वनेः विषयः। अस्मिन् पद्ये शब्दशक्तिमूलध्वनिः अस्ति इति खलु कथ्यते। सः नाम दुर्गालङ्घितविग्रहः इति तस्य उदाहरणम्। अस्मिन्नपि शब्दशक्तिमूलध्वनिस्थले अपि इतरवृत्त्या चारितार्थ्यं न सम्भवति इति पूर्वोक्तन्यायेनैव अवगन्तव्यं भवति। अर्थशक्त्युद्भवध्वनिः इति सः द्वितीयः प्रभेदः भवति। तत्र अर्थबलादेव वाच्यार्थबलादेव अर्थान्तरस्य प्रतीतिः भवति इति तत्र किञ्चित् अस्माभिः इदानीम् अवलोकनीयमस्ति। व्यङ्ग्यार्थप्रतीतौ वाच्यार्थस्य उपस्थितिः अवश्यं स्वीकरणीया अपेक्षिता भवति। यत्र यत्र भवन्तः व्यङ्ग्यार्थः अस्ति इति वदन्ति तत्र सर्वत्र वाच्यार्थोपस्थितिपूर्वकं व्यङ्ग्यार्थज्ञानम् इति। वाक्यात् वाच्यार्थस्य प्रतीतिः जायते। तर्हि वाक्यात् वाच्यार्थस्य प्रतीतिः कथं जायते इति जिज्ञासायां तत्र वाक्यविदः वाक्यज्ञाः वाक्यशास्त्रज्ञाः मीमांसकाः प्रक्रियां प्रदर्शयन्ति। ते प्रमाणनः। तत्र विशिष्य भाट्टाः अभिहितान्वयवादिनः तेषां वादसरणिमाश्रित्य विचारे क्रियमाणे अभिहितानाम् अर्थानाम् अन्वयः अभिहितानाम् अभिधया प्रतिपादितानां पदार्थानाम् अन्वयरूपः संसर्गरूपः वाक्यार्थः। तर्हि अभिधया पदार्थाः बोध्यन्ते, अनन्तरं तेषां पदार्थानां परस्परं संसर्गरूपः वाक्यार्थः बोध्यते इति अभिहितान्वयसरणेः तात्पर्यं। तत्र अभिधया पदार्थाः बोध्यन्ते, अनन्तरं तेषाम् अभिहितानां पदार्थानां संसर्गरूपः वाक्यार्थस्तु तात्पर्यवृत्त्या इति भाट्टाः आशेरते। तर्हि अभिहितानां पदार्थानां संसर्गरूपः वाक्यार्थः एव अभिधया न बोध्यते, किन्तु वृत्त्यन्तरेण तात्पर्याख्यवृत्त्या बोध्यते इति स्थितौ
व्यङ्ग्यार्थस्य प्रतिपादनं कथम् अभिधया कर्तुं शक्यम् इति अत्र प्रसंगे अभिहितान्वयवाद सरणिम् आश्रित्यापि अर्थशक्तिमूल ध्वनिरूपस्य ध्वनौ व्यङ्ग्यस्य अर्थस्य प्रतिपादनम् अभिधया कर्तुं न शक्यते इति विचारः। द्वितीया सरणिः अन्विताभिधानसरणिः। अन्वितानां पदार्थानाम् अभिधानं कथनम् इति तत्रापि प्राभाकर मते अन्विताभिधानसरणी अवलम्बिनः तत्रापि व्यङ्ग्यप्रतीतिः अभिधया वक्तुं न शक्यते। एकस्यैव विशेषरूपस्य अर्थस्य प्रतिपादने शब्दस्य संकेतग्रहः। तर्हि वाक्ये विद्यमान विशेषरूपः एकः अर्थः संकेत यः वर्तते तत्र संकेतग्रहः तं संकेतग्रहयुक्तम् अर्थं प्रतिपादयति अभिधा। व्यङ्ग्यः इति आलङ्कारिकैः उच्यमानः अर्थस्तु संकेतग्रहात् बहिर्भूतः असंकेतितः सः अर्थः। अतः अन्विताभिधानवादसरणिमाश्रित्यापि असंकेतितस्य अर्थस्य प्रतिपादनम् अभिधया भवितुं नार्हति कर्तुं न शक्यते इति विचारः। काव्यालङ्कारशास्त्रे लाक्षणिकेषु बहवः केचन मीमांसा प्रभावभूताः सन्ति आलङ्कारिकाः। ते अभिधया एव व्यङ्ग्योऽपि अर्थः प्रतिपाद्यते अवगम्यते इति प्रतिपादयन्ति। तत्र नैमित्तिकानुसारेण निमित्तानि कल्प्यन्ते इति अभिधावादिनः आलङ्कारिकाः मीमांसा प्रभावात् कथयन्ति। नैमित्तिकानुसारेण निमित्तानि कल्प्यन्ते इति प्रसिद्धः नियमः। तत्र निमित्तं कारणं, नैमित्तिकं कार्यं, नैमित्तिक कार्यानुसारेण कारणं कल्पनीयम्। यः व्यङ्ग्यार्थः इत्युच्यते सोऽपि शब्दादेव वेद्यः। तर्हि तस्य व्यङ्ग्यार्थस्य निमित्तं शब्दः एव। व्यङ्ग्यार्थः शब्दाद् वेद्यः, अर्थः नैमित्तिको भवति। नैमित्तिकस्य अर्थस्य प्रतिपादकः शब्दः निमित्तमित्युच्यते। तर्हि व्यङ्ग्यार्थः नैमित्तिकः शब्दाद् वेद्यः। तर्हि नैमित्तिकः व्यङ्ग्यार्थः, तस्य नैमित्तिकस्य व्यङ्ग्यार्थस्य प्रतिपादकः निमित्तभूतः शब्द एव इति। एवञ्च निमित्तं शब्दस्य निमित्तत्वं तु अङ्गीकर्तव्यमेव। निमित्तं तु द्विधा भवति, कारकम् अथवा ज्ञापकं। शब्दस्य अर्थप्रतिपादने कारकनिमित्तं तु न स्वीक्रियते, ज्ञापकनिमित्तमेव स्वीकरणीयम्। एवञ्च ज्ञापकनिमित्तमादाय व्यङ्ग्यार्थः शब्दादेव वेद्यः इति कृत्वा तत्र निमित्तनैमित्तिकभावरूपा अभिधाशक्तिः एव व्यङ्ग्यार्थस्य अपि प्रतिपादिका इति तेषाम् आशयः, अभिधावादिनाम् अमीषाम् आशयः। अत्र इदं समाधानम् अवगन्तव्यं। शब्दः ज्ञापकत्वरूपं निमित्तम् इति कदा वक्तुं शक्यते? यदा तस्य शब्दस्य तस्मिन् अर्थे संकेतग्रहः अस्ति। तर्हि संकेतग्रहयुक्तस्यैव शब्दस्य तदर्थप्रतिपादने निमित्तम् इत्यस्ति। प्रकृतस्थले तु व्यङ्ग्यस्थले तु व्यङ्ग्यस्य संकेतग्रहत्व अभावात् व्यङ्ग्यः अर्थः शब्दादेव जायमानोऽपि संकेतग्रहयुक्तताभावात् युक्तो नास्ति इत्यतः तस्य अभिधया वेद्यत्वं वक्तुं न शक्यते इति नैमित्तिकानुसारेण निमित्तानि कल्प्यन्ते इति नियमम् अवलम्ब्य यः पूर्वपक्षः अभिधावादिभिः कृतः तस्य निरासः ज्ञातव्यः अस्ति। प्रसिद्धः अलङ्कारिकः भट्टलुल्लटः
अस्ति सोपि अभिधावादी तस्य सः व्यञ्जनायाः निरासम् इच्छति व्यञ्जनां नाङ्गीकरोति सः कथयति सोऽयम् ईशोरिव दीर्घतरो व्यापारः इति अभिधाख्यः व्यापारः ईशोः इव दीर्घतरः इषुः बाणः एकेन प्रयत्नेन प्रयुक्तः यथा पुरोविद्यमानं लक्ष्यं शत्रुं सः क्रमशः कवचेन छिनत्ति हृदयेन अथवा कवचं छिनत्ति हृदयं छिनत्ति पश्चात् प्राणान् अपहरति एवञ्च एकप्रयत्नसाध्यतया कवचच्छेदः हृदयभेदः प्राणहरणम् इति कार्याणि जायन्ते तथा एकया एव वृत्त्या अभिधाख्यया सर्वेषामर्थानां प्रतीतिः इति सोऽयमिशोरिव दीर्घतरः व्यापारः इत्यस्य अर्थः तस्मात् यत्र व्यङ्ग्यार्थः ध्वनिस्थले भवद्भिरुच्यते सोऽपि व्यङ्ग्यार्थः अभिधावेद्यः एव इति कथयन् सः यत्परः शब्दः सशब्दार्थः इति शास्त्रनियमम् अवलम्ब्य प्रतिपादयति यत्परः शब्दः सशब्दार्थः इति यावन्तः अर्थाः सन्ति तत्परः भवति शब्दः तस्य शब्दस्य तावन्तः एव अर्थाः तावन्तः अपि अर्थाः इति अभिप्रयन् सः अत्र संगमयति व्यङ्ग्यस्थले अभिधावेद्यत्वं व्यङ्ग्यार्थानाम् अभिधावेद्यत्वं सः प्रतिपादयति अत्र ज्ञातव्यं समाधानमस्ति यत्परः शब्दः सः शब्दार्थः इत्यस्य न तथार्थः वेदवाक्यार्थ निर्णयप्रसङ्गे अस्य वाक्यस्य किं तात्पर्यम् इति ज्ञायते मीमांसकग्रन्थेषु यत्परः शब्दः स शब्दार्थः इति वाक्यस्य प्रसारः कुत्र इति प्रदर्शितं कथं वाक्यार्थः निर्णेतव्यः इति चेत् लोहितोष्णीषा ऋत्विजः प्रचरन्ति इति शेनयागप्रसङ्गे एकं वाक्यं विहितं लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इति शेनयागः इति विकृतियागः प्रकृतियागः ज्योतिष्टोमः ज्योतिष्टोमयागेपि एकं वाक्यं श्रूयते सोष्णीषा विनीतवसना ऋत्विजः प्रचरन्ति इति प्रकृतियागे सोष्णीषाः विनीतवसनाः ऋत्विजः प्रचरन्ति इति विकृतियागे शेनयागे लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इति अत्र ऋत्विक् प्रचरणम् इति अर्थः लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इत्यत्र ऋत्विक् प्रचरणरूपः अर्थः प्रकृतियागे एव सिद्धः पुनः विकृतियागे कथं पुनः विधीयते पूर्वं प्रकृतियागे विहितः कथं विधीयते नोपपद्यते खलु विधानम् इति शङ्कायां प्रकृतियागे विहितस्य ऋत्विक् प्रचरणस्य पुनर्विधानम् अत्र नास्ति तर्हि लोहितोष्णीषाः ऋत्विजः प्रचरन्ति इत्यस्य कोऽर्थः इति चेत् ऋत्विक् प्रकरणं तु प्रकृतिवत् विकृतिः कर्तव्या इति नियमेन प्रकृतियागे विहितत्वात् अत्र ऋत्विक् प्रकरणं तु अत्रापि स्वीक्रियते तर्हि अत्र किं विहितम् इति चेत् लोहितत्वमात्रं विहितम् इत्युच्यते अत्र उष्णीषत्वं वा ऋत्विक् प्रकरणरूपः अर्थो वा अनेन वाक्येन न विधीयते केवलं लोहितत्वं मात्र उष्णीषस्य लोहितत्वमात्रम् अत्र विधीयते इति निर्णयः क्रियते तर्हि वाक्ये उक्तानां शब्दानां प्रतिपाद्याः सर्वेपि अर्थाः अत्र न विधीयन्ते इति एकः अंशः एवमेव अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यत्रापि वाक्ये केवलं यागः विधीयते
दध्ना जुहोति इत्यत्रापि दधिरूपद्रव्यमात्रं विधीयते। सोमेन यजेत इत्यत्रि सोमः द्रव्यं यागश्च विधीयते इति एतेषां वाक्यानाम् अर्थ निर्णय प्रसंगे कथम अर्थः निर्णीयते इति सूक्ष्मीक्षिकया अवलोकनं क्रियते चेत् वाक्ये प्रमाणान्तरेण अप्राप्तस्यैव अर्थस्य विधानं प्रकृतात् वाक्यात् भवति इति सिद्धम्। न तु वाक्यघटकीभूतैः शब्दैः सर्वैः अर्थानां विधानम् इति। तर्हि इदानीं किमागतं शब्दः यत्परशब्दः सशब्दार्थः इति नियमः सर्वेषाम् अर्थानां प्रतिपादनार्थं शब्दः प्रयुक्तः इति तु न संभावनीयम्। पूर्वपक्षिणा तथा भ्रान्त्या किमुक्तं वाच्यलक्ष्यव्यङ्ग्यरूपाः सर्वेपि अर्थाः अभिधेयैव वेद्याः इत्युक्तं। किन्तु न तथा। यत्परशब्दः सः शब्दार्थः इति नियमस्तु प्रमाणान्तरेण अप्राप्तस्य अर्थस्यैव विधाने एव अस्ति इत्यनेन अत्र अस्माभिः व्यङ्ग्यस्य अर्थस्य प्रतिपादनं अभिधया कर्तुं शक्यम् इति निरूपयितुं प्रमाणत्वेन स्वीकृतं वाक्यम् अत्र न संगच्छते इत्यपि अवगन्तव्यं। किञ्च वाच्यलक्ष्यव्यङ्ग्यरूपाणाम् अर्थानां त्रिविधानामपि प्रतिपादनम् एकया वृत्त्या न शक्यते इति अन्योपि अंशः ज्ञातव्यः। यदि तथा तर्हि लक्षणावृत्तिः पृथक् कुतः मीमांसकैः अङ्गीकृता? लक्षणावृत्तिः अभिधया एव वेद्यत्वं स्यात् खलु। तस्मात् अत्र इदम् अवगन्तव्यं, यावन्तः अर्थाः तावतां सर्वेषामपि अर्थानाम् एकवृत्ति अभिधावृत्तिवेद्यत्वम् इति भट्टलुल्लटस्य आशयः दुरुपपादः एव इति एकः विषयः अवगन्तव्यः। पुनः इदानीं वाच्यार्थस्य व्यङ्ग्यार्थस्य च महान् भेदः वर्तते, लक्ष्यार्थस्य व्यङ्ग्यार्थस्य च महान् भेदः वर्तते इत्यपि अंशः अत्र वस्तुतः उपपादनीयः। अनन्तरम् अनुमानेन व्यङ्ग्यार्थः वेद्यते, अतः व्यञ्जनावृत्तिः नापेक्षते इति महिमभट्टप्रभृतिभिः उच्यते। तदपि असङ्गतमेव इत्यवगन्तव्यं। तत्र भ्रमधार्मिकविस्रब्धः इति प्रसिद्धे उदाहरणे पुंश्चली कथयति गोदावरी नदीतीरे भ्रमन्तं धार्मिकं पुरुषं प्रति। भ्रमधार्मिकपुरुषः धार्मिक विस्रब्धः विश्वस्तः सन् भ्रम। किमर्थम् इति चेत् अत्र गोदावरी नदीतीरे विद्यमानः यः शुनकः आसीत् सः शुनकः दृप्तसिंहेन मारितः अस्ति इति। अत्र अनुमानं तावत् गोदानदीतीरं श्वभीरुभ्रमण अयोग्यं सिंहवत्वात् इति। किन्तु इदम् अनुमानं न संगच्छते। हेतुः अत्र व्यभिचरितः। सिंहोत्वरूपः हेतुः सिंहः अस्ति इत्यत्र किं प्रत्यक्षं न प्रमाणं। शब्दप्रमाणं स्वीकुर्मः इति चेत् वक्त्री पुंश्चली अस्ति, तस्याः वाक्यं तु अप्रमाणम् इत्यतः अत्र सिंहवत्वं स्वीकर्तुं न शक्यते। किञ्च श्वभीरुः धार्मिकः पुरुषः सिंहभीरुः भवत्येव इत्यत्र नास्ति व्याप्तिः। तस्मात् कारणात् अत्र अनुमानेन व्यङ्ग्यार्थप्रतीतिः न भवति। व्यङ्ग्यार्थस्तु मा भ्रमा इति, भ्रमणनिषेधः व्यङ्ग्यः अर्थः, भ्रमणनिषेधरूपः अर्थः अत्र न प्रतीयते इति एकः विषयः। किञ्च रसोपि अनुमानेन प्रतिपादयितुं न शक्यते। दुष्यन्तः शकुन्तलाविषयकरतिमान् तथाविध चेष्टावत्वात्
इति अनुमानं क्रियते चेदपि तत्र दुष्यन्ते शकुन्तलाविषयकरतिः अस्ति इति अनुमानेन ज्ञायेत, किन्तु सहृदयेन अनुभूयमानः शृङ्गाररसः तेन न ज्ञायते इत्यतः संक्षेपरूपेण एतद् अंशद्वयम् अत्र उक्तम्। एवम् अनुमानं रसादीनां बोधनक्षमं न भवति इति एकः विषयः। एवं यद्यपि व्यञ्जनावृत्तिः इति महान् विषयः अस्ति, उक्ते निर्दिष्टे काले प्रतिपादयितुं यत्नः विहितः। श्रोतृभ्यः सर्वेभ्यः अपि मदीय प्रणामान् विनिवेद्य अहम् अत्र विरमामि।